महापापानि पापानि गीता ध्यानं करोति चेत् वचन स्पर्शं न कुर्वन्ति हरिवीरनमम्बसा गीताया पुस्तकं यत्र पाठं प्रवर्तते तत्र सर्वाणि गीतानि प्रयागादीनि तत्र वै सर्वे देवास्य ऋषयो योगिनः पन्नगाश्रये गोपाला गोपिका वापि नारदोद्धवपार्षदैः सायोध्यायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारश्च पठनं पाठनं सुतं तत्राहं विचितं पृथ्वी निवसामि सदैव हि गीताश्रयोऽहं दिशामि गीता मे चोत्तमं गृहं गीता ज्ञानमुपाश्रित्य त्रीलोकान् पालयाम्यहं गीता मे परमा विद्या ब्रह्मरूपा न संशयः अधमात्राक्षरानित्या स्वरिवाच्यपदार्पिता सिद्धानन्देन कृष्णेन प्रोक्ता सम्पदोजनं वेदत्रयी परानन्द तत्त्वार्थज्ञानमञ्जसा योष्टादशे नित्यं नरो युक्तमानसः ज्ञानसिद्धिं च लभते ततो याति परां पदं पाठे समस्तसम्पूर्णे तदर्थं पाठमाचरे तदा गोदानजं पुण्यं लभेनादसंशयः दिवावपठमानस्तु गङ्गास्नानमलभते षडङ्गं जपमानस्तु सोमयागफलं लभेत् एकाध्यायं द्वयो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति रणो भूत्वा वसेक्षरम् अध्यायश्लोकपादं वा नित्यं यपठते नरः त्रयादिनरदाम्यापन् अनुपानं वसुन्धरे गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं दौत्रीमेकं तदर्थं वा श्लोकानां यपठते नरः चन्द्रलोकमवाप्नोति वर्षाणामैकं ध्रुवं गीतापाठसमायुक्तो मृतो मानुषां भवेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमम् गीते तुच्छार संयुक्तो नियमानो गतिं लभेत् गीताश्रवणासक्तो महापापयुतो विवा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूमिशः जीवन्मुक्तसविज्ञेयो देहान्ते परमं पदं गीतामाश्रित्य बहवो भूमिजोषधवादेः निर्धूतकर्मशालोके गीतायाः परं पदं गीताया पठनं कृत्वा महाकर्मणेन पठेत् वृथा पाठो भवेत् तस्य श्रम एव वृथा उत्तरः एतन्मात्रसंयुक्तं गीताभ्यासं करोत्यः स तत्फलमवाप्नोति दुर्लभां गरिमां प्रियाम् सूत उवाच महात्म्ये तद्गीताय मया प्रोक्तं सनातनं गीतां ते पठेदस्तु यदुक्तं तत्फलं लभेत् मंगलम श्री कुरुक्षेत्र रणशोणिहारिणे पार्थसारथि रूपाय गीताचार्याय मंगलम मंगलम यादवेन्द्राय महनीय गुणात्मने वसुदेव